சீதாபதி ராம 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 ராம. நம்மளுக்கு கேமரா அடிக்கடி ஸ்டக் ஆகுது. படிச்சு கொஞ்ச நேரம் படிச்சு விட்டேன் இப்போ. சரி, ஓகே. ராம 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 சீதாபதி ராம ராம ராம. நம்ம ஏற்கனவே வந்து விட்டது என்னன்னா 44வது அத்தியாயத்தோட 10வது ஸ்கந்தம் பாகவதம், ஸ்ரீமத் பாகவதம் 10வது ஸ்கந்தம் 44வது அத்தியாயத்தோட பூர்த்தி பண்ணியிருக்கோம். இப்போ 45 அத்தியாயம் பாராயணம் பண்ணலாம். ராம ராம ராம. அத பஞ்ச சத்வாரிம்ச அத்தியாய. शेषगोवाच पितरौ उपलब्धर्थः विदित्वा पुरुषोत्तमः महाबुद्धिर्निजां मायां तदा न जनमोहिनीम् उवाच पितरावेत्य साकृजः सा पुदर्शभः प्रश्रयवणत प्रतिप्रीणन् अम्बदादिति सादरम् नास्मत्तो युवयोस्तात् नित्योत्कण्ठितयोरपि बाल्यबहुण्डकैशोरः पुत्राप्यमभुवन् क्वचित् न लब्धः दैव हदयोर्वासो नो नौ भवदन्तिके यं बालपितृके हस्तः पिन्तन्ते लाडिता मुदम् सर्वत्र संभवो देहो जनितः पोषितो यदः स दैवव्याधि निवेशम पितृमर्त्यः सतायुषः यस्तैरात्मजः कल्प आत्मना च धनेन च प्रत्यन्न तत्यात्म प्रत्यः स्वमांसं खादयन्ति हि मातरं पितरं प्रत्यम्बार्यं सात्वं सुदं शिशुं मूलं प्रबन्धं च कल्प विप्रत् स्वसन् मृतः तन्नावकल्पयो कंसन नित्यमुत्विग्न चेतसोः मोघमेदे व्यतिक्रान्तः दिवसः वामनच्युतोः तक्षन्तमर्कतस्तादः मानतो मादर्नौ परतन्द्रयोः अगुरुपदौर्वां सशोषां क्लिष्टयोर्दुर्हृदा दृशं. शिशुवाच इति माया मनुष्यस्य हरिर्विश्वात्मनो गिराः मोहितौ अङ्गमारोप्यः परिष्वज्य आबुदुर्मुदं सिञ्चन्तौ अश्रुधाराभिः स्नेहभाषेण चावृतौ न किंचिदोचतो राजन् बाष्पकण्ठौ विमोहितौ एवं आस्वास्य पितरः भगवान् देवकी वसुतः महादामहं सुन्दो उग्रसेनम यदुनाम अगरुण्ठवम् आह चास्मन् महाराजः प्रजश्चाज्ञप्तुम् अर्हसि एयादि शापति यदिभिर्नासितव्यं नृपासने मयि भृत्य उपासीने भवदो विबुधादयः बलिं हरन्त्यपणतः कुमुदान्य नराधिपः सर्वान् स्वज्ञादि सम्बन्धान् दिक्भ्यः कंसभयाकुलान् यदवृष्ट्यान्तकं मधुदासार्क कुकुरादिकान् सभाजितान् समास्वास्य विदेशावासकर्षितान् न्यवासयत् स्वगेहेषु चित्तः सन्तर्प्य विश्वकृत्य कृष्णसङ्घर्षणभुजैर्गुप्तः लब्धमनोरथः गृहेषु रेमिरे सिद्धः कृष्णराम गदज्वराः वीक्षन्तो आहः प्रीदा मोहन्दमदनाम्बुजं नित्यं प्रमोदितं श्रीमत् सदयस्मितवीक्षणं तत्र प्रभयसो आप्यासन् युवानो अधिपलौ च सः पिबन्त अक्षरमुखं तस्य मुखाम्बुज सदाम मुहुः अदनन्तं समासत्य भगवन् देवकी सतः सङ्घर्षणस्य राजन्त्र परिष्वज्येदमूचतुः पितर्विवाप्यां स्निग्धाभ्याम् अपोषितव लाडितव पुरुषं पितृ अप्यधिका प्रीतिर् आत्मजेष्वात्मना अभिः स पिता सा च जननिः यौव पुष्टिनां स्वपत्रवत् सुसन्न बन्धुभिर्सृष्टान् अकल्पिः कोशरक्षणे यादुह्यं प्रचन्तात भयं च स्नेह दुःखितान् न्यादिन् वह दृष्टमेष्यामः विदाय सुवर्णं सुगम एवं सान्त्वय्य भगवन्तं सब्रजमच्युतः वास अलङ्कार कुप्यात्ये अर्हयामास सादरम इत्युक्तस्त परिष्वज्यः नन्दः प्रणयविह्वलः पूरयन् अशुभिर्नेत्रहे सह गोपैर्व्रजं ययो आदस्वरसुधो राजनपुत्रयोः समकारयत् पुरोदशा ब्राह्मणश्च यथावत् तेजसंस्कृतिं देव्य दत्त दक्षिणा गावः रुक्ममालः स्वलंकृतः स्वलंकृतेभ्य सम्पूज्यः सवत्सा क्षोममालिनिः या कृष्णराम जन्मक्षे मनोदत्ता महामतिः पाश्चात् आदात् आदस्पत्यः कंसेन आधर्मतो हृदाः अदस्य संस्कारत्वजत्वं प्राप्य सुब्रतं तत्कर्तृ यदुकुलाचार्यात् गायत्रमवृतमस्थितौ प्रभुः सर्वविद्यानं सर्वज्ञो जगदीश्वरौ नान्यसत्तम् अलज्ञानं गोहमानव नरेहरिः अदो गुरुकुलः वासम् इच्छन्तौ उपजग्मधुः काश्यं शान्तिपनिम नामः ह्यवन्तिपुरवासिनं यदोपसाद्य दौ तान्तौ कुरः वृत्तिमानिन्तितां राहयन्तौ उपेदौ स्म भक्त्यः देवमिवातृदौ तयत्वरस्तुष्टः सुत्वभावानुवृत्तिभिः प्रवाच्य देवान् अखिलान् साङ्गोपनिषतो गुरुः सरहस्यं धनुर्वेदं धर्मान् न्यायपदांस्तदां तदा चान्वीक्षिकीं विद्यां राजनीतिं च षट्विधां सर्वनरवरश्रेष्ठौ सर्वविद्याप्रवर्तकौ
सकल निगत मात्रेण तौ संजक्रह दुर्नृप अहोरात्र चतुष्ष्ट्या संजत्तव दावदी कलह पुरतक्षणया आचार्यम छन्दयामास दुर्नृप तजस्तयोस्तम महिमानम् अद्भुतम संलक्ष्य राजन् अधिमानुष्यं मदिमे राजन् अधिमानुष्यं मदिमे सामन्त्रपत्न्या स महार्णवे मृदम बालं तपसे परयां बभूवः तदित्यदारुह्य महारथौ रदम प्रभासम असत्यः दुरन्त विक्रमौ वेलमुपप्रज्य निशीदधुः क्षणम सिन्धुर्विदित्पास्करम् आहरत्तयोः तमः भगवानाशु गुरुपुत्र प्रदीयतमसो असाविहत्तगावग्रस्तः बालको महोदर्मिणा समुद्रवाच नैव आहर्षमहं देवदैत्यः पञ्चजनोर्महान् अन्धजलचरः कृष्णः सङ्गरूपधरोऽप्यसुरः आस्ते तेन हृदो ननमं तच्छुत्वा सत्परमप्रभुः जलमाविश्य तं हत्वा नापश्यत् उदरे अल्पगम तदङ्गप्रभवं सङ्गमादाय हर्षदमागमत् हद संयमनिम नाम यमस्य तैतं पुरीं हत्वा जनार्दन सङ्गम प्रदत्मौ सहला आयुधः सङ्गणह्रादमागन्यः प्रजा संयमनो यवः तयो सपर्जं महदिम चक्रे भक्त्युपबृंहितां वाचावणतः कृष्णं सर्वभूताशयालयं लीला मनुष्य हि विष्णुः यवयोः करवामि किं श्रीभगवानुवाच गुरुपुत्रमिहानीतं यजकर्म निबन्धनम् आनयस्म महाराज मत्स्यासन पुरस्कृतः अतिथितेन उपानीतं कुलपुत्रं यदुत्तमं तत्त्वा स्वगुरवे भूयो ऋणेष्वेदि तमुचतुः गुरुर्वाच सम्यक् सम्पादितो वत्सः भवत्यं गुरुनिष्क्रियः कोन युष्मत्तिदुगुरो कामानम् अवशिष्यते गच्छतं स्वगृहं वीरः कीर्तिर्वामस्तु आवने छन्दंसि यादयामानि भवन्तिः परत्र च गुरुनैवम् अनुज्ञातः तदेन अनिलसंरंहसा आयादः स्वगुरन्तादः पर्जन्य ननदेनत्वै समनन्तन प्रजासर्पा दृष्ट्वा रामजनातनौ आवस्यन्त्यो बह्वहानि नष्टलब्धधना इव इति श्रीमद्भागवते महापुराणे दशमस्कन्धे पूर्वार्थे गुरुपुत्र आनयनं नाम 540 अध्यायः। श्री हरिनम शर्मः और गोविंद गोविंद जय जनिकांत स्वामी जय जय राम राम। राम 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 अदशचत्वारिंशत् श्रीशुकोवाच ऋषिण प्रगुरोमन्त्री कृष्णस्य दैतसखः शिष्यः बृहस्पते साक्षात् उत्तमो बुद्धिसम्पत्तमः रमः भगवान् पृष्ठं द्वक्तमेघान्तिनमपजत् गृहीत्वा पाणिना पाणिमं प्रपन्नाति हरिः कच्चोत्तव व्रतं सम्यः पितृतौ प्रीतिमावह गोविन मत्योगादिं मत्सन्देशे विमोचय ता मन्मनस्कः महात्मानः मदत्ते त्यक्तदेहिकः मामेव दयितं श्रेष्ठमात्मानं मनसा गतः ये त्यक्तलोकधर्मश्च मदत्ते तान् विपर्यहं मयिदा प्रेयसां प्रेष्ठदूरस्ते गोकुलस्त्रियः स्मरं च अङ्गविमुह्यन्ते बृहत्कण्ठ्या विस्मलः तारयन्ते अधिकृष्णः प्रायप्राणन् कदञ्चनः प्रत्यागमनसन्देशे बल्लभ्यो मे मदात्मिकाः श्रीशुकोवाच इत्युक्तौ उत्तमराजन् सन्देशं भर्तृरात्रतः आदाय रथमारुह्य प्रयुः नन्दगोकुलं नन्दव्रजं श्रीमान् विलम्बोच्यति विभावसौ चन्नयानः प्रविशतम यत्पशुनम कुलरेणुभिः वासिदत्तो अभियुध्यद्भिर्नादितं षष्ठिभिर्वृषिः तावन्तिभिश्च वास्राभिर्रूदोपारिः स्ववत्सरान् इतस्ततः विलङ्गद्भिर्गोवत्सैर्मण्डितमसितैः कोदोः शब्दाभिरापं वैरणं स्मरणेन च गायन्तिभिश्च चर्मणिः सुबाणिः बालकृष्णयोः स्वलङ्कृताभिर्गोविभिर्गोभिश्च सुविराजिताम् आज्ञार्कादि अदितिको विप्र पितृदेवार्चनान्वितिः धूपदेवश्च बाल्यश्च गोभावासित् मनोरमं सर्वतः पुष्पितवनं त्यजालकुलनादितं हंसकारण्डवागिर्निः पद्मषण्डश्च मण्डितं तमागतम समागम्यः कृष्णस्यानुसरं प्रियं नन्दप्रियः परिष्वज्य वासुदेवदीया आर्चयत् वेजितं परमान्येन वे सम्वेष्टितं कशिपौ सुगम कदश्रमं पर्यपृच्छत् पादसंवाहनादिभिः कश्चित् अङ्गमहाभाग सः न सुरनन्तलः अस्ते
कौशल्यपत्यात्यैर्युक्तो मुक्तः सुहृतः तिष्ठ कंस हतपापः साणकस्पेन पप्पणः साधनं धर्मशीलनं यदनं त्वेष्ट यः सदा अविस्मरदन कृष्णो मादरं ससुतसगिन् वामन् वचं चात्मनादं गावः बन्दावनं गिरिमे अप्यायास्यति वो विधः स्वजनान् सुखदीक्षितम् दर्शितरक्ष्याम तत्पत्रम सुनसम सुस्मितेक्षणम् दावक्निर्वादवर्षश्च वृषसर्पाश्च रक्षितः दुरत्येभ्यः कृष्णेन सुमहात्मना स्मरतं कृष्णबीर्याणि लीलाभाङ्गनिरीक्षितम् अशतं भाषतं चाङ्ग सर्वान् शीतलक्रियः सरिच्चैलवनोत्यषत् मुहन्तपदभूषितान् आक्रीडान् निक्षमाणान् मणो यादि पदात्मदां मञ्जकृष्णं चरामं च प्राप्ताभिः सुरत्तमं सुवर्णम् अहदत्ताय गर्गस्य वचनं यदा कंसं नाहायुधप्राणं मल्लौ गजपतिं ततः अवदिष्टमन्दिरयैव पशुनिव मृगाधिपः ताडत्रयं महासारं धनुर्यष्टिं युवे पराट् भवञ्चैकेन हस्तिनः शब्दाहमददात् गिरिं प्रलम्बधेनुः अरिष्टं कृष्णतृणावर्तो महादयः दैत्यः सुरासुरजितः हठादेनः लीलया शिशुवाच इति संस्मृत्य नन्दः कृष्णमनुरक्तधीः अत्युत्कण्ठो अभवद्दूष्णीं प्रेम प्रसरविह्वलः यशोदा वद्यमानः पुत्रस्य चरितानि च शृण्वन् अशून्यवासाक्षित् स्नेहश्रुतवयोधरा तयोरत्त भगवति कृष्णनन्द यशोदयोः वीक्षाणरागं परमं नन्दमाहो तवो मुदा उतवाच इवांश्लाघ्यतमो नूनं देहिनामिकं भारत नारायणे अखिलगुरौ यत् हृदा मतिरितृषि येदो हि विश्वसच्च वेदयोनि राममुहन्तपुरुषप्रधानम् अन्वीयबोधेशविलक्षणस्य ज्ञानस्य च शादयमो पुराणं यस्मिन् जनः प्राणवियोगकाले क्षणमसमावेश्य विशुद्धं निष्कृत्य कर्माशयम् आसु यादि परां गतिं ब्रह्ममयो अर्कवर्णः तस्मिन् भवन्तौ अखिलात्मदेहेदो नारायणे कारणमर्त्यमूर्तौ भावमिदत्तं इन्द्रं महात्मन् किं वापशिष्टं यवैः सुकृत्यम् आगमिष्यत्यधिर्केन कालेन भजवच्छदः प्रियं विदास्यते पुत्रर्भगवान् सात्पदां पदिः हत्वा कंसं रङ्गमध्ये तदेवं सर्वसात्पदाम यथा समागत्य कृष्णः सत्यं करोति तत् मागित्यदं महाबाहुर्लक्षतः कृष्णमन्तिके आन्ध्रहृदिच्च बोधानमास्ते ज्योतिरिवैतसि न ह्यस्यास्ते प्रियः कश्चिन्नाप्रियो वास्त्यवानिनः नोत्तमनादमो नाभिः समानस्य असमो अविवा न माता न पिता तस्य न भार्या न सुतादयः नात्मीयो न परश्चाभिः न देहो जन्म एव च न चास्य कर्मवान् लोके सन्नस्य योनिषु क्रीडत्तसो अभिसाधनं परित्राणाय कल्पते सत्यं रजस्तम इति भजते निर्गुणो गुणान् क्रीडन् अधीतो अत्र गुणः सृजत्यवधि हन्त्यजः यदा ब्रह्मरिकातृष्ट्या प्राप्यदेव महीयते चित्ते कर्तव्य तत्त्वं कर्तव्यवाहं धिया स्मृतः यवयोद्येव नैवायम् आत्मजो भगवान् हरिः सर्वेषाम् आत्मजो ह्यात्मा पिता माता स ईश्वरः दृष्टं सदं बोधभवत् भविष्यत् स्ताश्नुश्चरिष्णुर्महदल्पकं च विनाच्युतात्वस्ततरां न वाच्यं स एव सर्वं परमार्थबोधः एवं शास प्रबोधर्व्यधीता नन्दस्य कृष्णाचरस्य राजन् गोप्यः समुत्थाय निरूप्य देवान् वस्तून् समुपचर्य ततिन्यमन्तम् सादीपदीप्तैर्मणिभिर्विरेजुरज्जुर्विकर्षद् भुजगङ्गणसजः सरनितम्बस्तनं हारकुण्डलत्रुषत्खगोलारुण कुङ्कुमाननाः उद्गायदीनाम् अरविन्दलोचनं रजाङ्गनानां दिवमस्पृशत् त्वनिः दत्तश्च निर्मन्थन शब्दमिश्रितो निरस्यते येन दिशाम् अमङ्गलम् भवत्युदिते सूर्यनन्दत्वारि रजोगसः दृष्ट्वा रतं साधुकम्बं काश्यायमिति च ब्रुवन् आकुल आगत किं वा यः कंसाय अर्थकसाधकः येन देतः वधुपरिम कृष्णः कमललोचनः किं साधयिष्यत्यस्माभिर्वर्तुः प्रेतस्य निष्कृतिम् इति स्त्रीणां वदन्तीनाम् उत्तमो अगात् कृदाक्ष्णिकः श्री हरिनमः शरणमः गोविन्द गोविन्द अद शब्द सत्पारं सत्यः श्रीशुभवच ताम्भेक्ष कृष्णानुचरं व्रजस्त्रियः प्रलम्बबाहुं नवकञ्चलोचनं पीताम्बरं पुष्करमालिनं लसत् मुहारविन्दं मणिमृष्टकुण्डलम् अद शब्द सत्पारं सत्यः श्रीशुभवच
तं यक्ष कृष्णानचरं ब्रजस्त्रियः प्रलम्ब बाहुं नवकञ्चलोचनं पीताम्बरं पुष्करमालिनं रसत् महारविन्दं मणिमृष्टकुण्डलम् शुचिस्मिताको अयम् आविश्य दर्शनः कस्य कस्याच्युत वेशभूषणः इति स्म सर्वः परिबभ्रोरुत्सुकाः तमुत्तमश्लोक पदाम्बुजाश्रयम् तं प्रश्रयेण अवनतः सुसत्कृतं सप्रीडहासेक्षणं सुन्दरतादिभिः रहस्य पृच्छन् उपविष्टमासने विज्ञाय सन्देशहरम रमावदेः जानीमस्त्वं यदुपदेः पार्षदं समुपागतम् अत्र हि प्रेषित पितृर्बहुवन् अत्र पुत्रर्भवान् प्रियशिखर्षया अन्यद गोव्रते तस्य स्मरणीयं न चक्ष्महे स्नेहानबन्तवन्तन मुनेरपि सुदस्यजः अन्येष्वत्कृतः मैत्री यावदत्त विडम्बनं पंपिस्त्रेषु कृता यत्वत् सुमनस्त्विव यषट्पदैः यस्वं त्यजन्ति काणिका अहल्पं द्रौपदीं शुचः अधीतविद्यः आचार्यं ऋतुजो यत् दक्षिणं वेदफलं रक्षम भुक्त्वा चादितयो पुरुषं रक्तमृगस्तदारण्यं चार भक्त्वा रथं स्त्रियं यदि कोप्य हि कोपिन्ते कदवाक्यकायमानसः कृष्णदोदे व्रतं जाते उत्तमे त्यक्तलौकिकः गायन्तः प्रियकर्माणि उदत्यश्च गतक्रियः तस्य संस्मृत्य यानि कौशलबाल्ययोः आशिन् मधुकरं दृष्ट्वा ध्यायन्ते कृष्णसङ्गमं प्रियप्रस्ताविदं दोदमं कल्पयित्येतमब्रवीत् गोप्योवाच मधुपकितवपन्तो मा स्पृशाङ्घ्रीं स्वपत्न्याः कुचविलुलितं मङ्गलकुङ्कुम स्मर्शुर्विभिन्नः बहुध तन्मानिनीनां प्रसादं यत् सतसि विडम्प्यं यस्य दूतस्त्वमितृक् सकृत आदरसुधां स्वां महिनीं सकृत आदरसुधां स्वां मोहिनीं पाययित्वा सुमनस इव सत्यस्तत्तयजे अस्मान् भवातृक् परिचरति कथम तत्पादपत्वं तु पत्वा शपिपदश्रुतचेद उत्तमश्लोकजल्पैः किमिह बहुषडङ्ग्रे गायसि त्वं यदूनाम् अधिपतिम् अगृहाणम् अकृतो नः पुराणं विजयसखसखीनां गेयतां तत्प्रसङ्गः शपितकुचरुचस्ते कल्पयन्ति इष्टमिष्टाः दिव्यपुविश्च रसायां खा स्त्रियस्तद्दुराभाः कपटरुचिरः स पुरोविजृम्भस्य यास्युहं चरणरज उवास्ते यस्य बोधिर्वयं का अपि च कृपणपक्षे उत्तमश्लोकसर्तः तस्य सरसि पादं वेत्यहं चाडुकारिरनुनय विदुषस्ते अप्यत्य दौत्यैर्मुखन्तात् सकृत इह विसृष्टा पत्यन्यलोका प्रसिद्धते अकृतछेदाः किं नु सन्देयमस्मिन् लिखयुरिव कवीन्द्रं बिभ्यते लुप्तधर्मा स्त्रियमकृतविरूपां श्रीजितकामयानां बलिमपि बलिमात्मा वयस्तयत् त्वांशवत् यस्तद् अलम् असितसख्यदुस्त्यजस्तत्कदार्थः यत् अनुचरितलीला कर्णपीयूषविप्लुट् सकृत अदन विधूतत्वन्तधर्मा विनष्टाः सपदि गृहकुटुम्बं दीनमुत्सृज्य दीन बहव इह विहङ्ग भिक्षुचर्यां चरन्ति अयं हृदमिव जिह्मव्याहृतं सत्शतदानाः कुलिकरुतमिवाज्ञाः कृष्णपद्मो हरिण्यः असकृते दत्त तन् नः स्पर्श रसकृते दत्त तन्नः स्पर्शतीव्र स्मररुच उपमन्त्रिणन् वन्यदाम् अन्यवार्ताः प्रियसख पुनराः प्रेयसा प्रेषित किं वरय किं अनुरन्ते मानिनीयो असि मे अङ्ग नयसि कथमिहास्मन् दुस्त्यजत् त्वन्तपार्श्वं सततमुरसि सौम्य श्रीवधु सागमास्ते अभिपदपदुर्याम् आर्यपुत्र अधुना आस्ते स्मर्दस पितृगेहान् सौम्य बन्तुश्च गोपान् क्वचिदपि स खादा न किङ्करीणां गृणीते भुजम् अकुरु सुखन्तं मुद्यदास्यत् कदा नु शिशुवाच अधोत्तपो निसंजैव कृष्णदर्शनलालसः सान्त्वयेन प्रियसन्देशे गोभिरिदम् अभाषत उतवाच अहो योऽयं स्म पूर्णतो भक्त्यो लोकपूजिताः वासुदेव भगवती यासामित्यर्पितं मनः दानव्रत तपो होम जपस्वाध्याय संयमे श्रेयोभिर्
विपरीतश्चान्यः कृष्णभक्तिः साध्यते बहुत उत्तम श्लोक है, बहुत उत्तम श्लोक है। भवदीभिरनुत्तम भक्ति प्रवर्तिता दृष्टः मुनीनाम् अपि दुर्लभा दृष्ट्या पुत्रं पदिन विदेहान् स्वजनान् भवनानि च यत्त्वा वृणीत यूयं यत् कृष्णाख्यं पुरुषं परम सर्वात्मा भावो अविधिकृतो भवदीनाम् अधोक्षजे रखेन महाभाग महान् मे अनुग्रह कृतः श्रूयतां प्रिय संदेशो भवदीनां सुभावः यमादाय गदो वत्र अहं भर्तुः रहस्करः। श्री भगवानुवाच भवदीनां योग मे न हि सर्वात्मना क्वचित् यदा बोधानि बोधस्य कं वायुवाक्निर्जलं महि तदा हम च मनप्राणबोधेन्द्रिय गुणाश्रयः आत्मन्येवात्मना आत्मानं विसृजे हन्ति अनुपालये हन्यानुपालये आत्ममायानुभावेन बोधेन्द्रिय गुणात्मना आत्मज्ञानमय सत्तः व्यतिरिक्तो अगुणान्वयः सुषुप्ति स्वप्न जागृतिर्माया वृत्तिभिर्यीयते येनेन्द्रियार्थं ध्यायेत् मृषा स्वप्न वदुत्थितः तन्निरन्त्यादिन्द्रियाणि स्वविनित्र प्रत्यपत्यते यदन्तः समं नायो योग सांख्यं मनीषिणां त्यागस्तपोतमः सत्यं समुत्क्रान्त इवावगः यत्त्वहं भवदीनां वै दूरे प्रत्यप्रियो दृशां मनसः सन्निकर्षार्थं मनोबदलत्यानकान्तिय यदा दूरतरे प्रेष्ठे मनः आवेश्य वर्तते स्त्रीणां च न तदा चेदः सन्निकृष्टे अक्षिगोचरे मय्यावेश्य मन कृष्णं विमुक्ता शेषवृत्ति यत् अनुस्मरन्ते यो मां नित्यम् अचिरान् माम् उपैष्यते या मया क्रीडितः रात्र्यां वने अस्मिन् रजास्ततः अलप्तरासाः कल्याण्यो मा आहुर्मत्यर्य चिन्तयः। श्रीशुकोवाच एवं प्रियमदा आदिष्टम् आहन्य गजयोषितः ता ऊचुरुत्तमं प्रीतस्य तत्सन्देशगतस्मृतिः गोप्योचुः दृष्ट्या हृदो हदकंसो यदो नाम सानुको अगकृत्य दृष्ट्या आप्तलप्त सर्वात्महे कुशल्यास्ते अच्युतादनः कश्चित् गदाखरः सौम्यः करोति परयोषितां प्रेदिम्नः स्निग्धः सम्प्रीड आसोदारेक्षणार्चितः कदं रतिविधो विशेषज्ञः प्रियश्च परयोषितां नानुपत्येत तत्पखिर् विप्रमैश्चानुभाषितः अविस्मरदेन साधुः गोविन्दः संस्कृतः क्वचित् क्वश्चिमत्य पुरस्त्रीणां ग्राम्यः स्वैरकथान्तरे तां किं दाह किं निशा सरदे यासु तदा प्रियाभिवृन्दावने कुमुदकुन्त शशाङ्करम्ये रेमे क्षणचरणनोपुर रासगोष्ठ्याम् अस्माभिरीडितं मनोज्ञगतः कदाचित् अप्यशदीः रासस्तब्धः स्वकृतया शुचा सञ्जीवयन् नुनो गात्र यदेन्द्रो वनमम्बुदैः अस्मकृष्णः यादे प्राप्तराज्यो हदा हिदः नरेन्द्रकन्यामुत्पाह्य हिदः सर्वसुहृत्पदः किमस्माभिर्वनोगोभिरन्याभिर्वा महात्मनः श्रीपतिराप्तकामस्य क्रियदत्तः कृतात्मनः परं सौख्यं हि नैरास्यं स्वैरिण्याप्याः पिङ्गला तज्जानदीनां न कृष्णे तदाप्यासा दुरत्यय उत्सहेद संयुक्तम् उत्तमश्लोकसंविदम् अनुच्यतपि अस्य श्रीरङ्गान् न च्यवदे क्वचित् सरिच्चैलवणोत्तेष गाववेणुरवा इमे सङ्कर्षणसहायेन कृष्णेनाचरिताः प्रभो पुनः पुनः स्मारयन्ते नन्दगोपसुतं पद श्रीनिकेते तत्पदकैर्विस्मर्तुं नैव शक्नुमः कत्याललितयोदार आसलील अवलोकनैः मात्यगिरा हृदस्दिः कदं तं विस्मरामहे। हे नादा, हे रमानादा, रजनादा, आर्तिनाशना मक्तमुत्तर गोविन्द गोकुलं रजनार्णवात्। शिशुवाच तदस्थ कृष्णसन्देश जवेद विरहज्वरः उत्वमं पूजयान् चक्रुः ज्ञात्वा आत्मानमधोक्षजम् उवासकल्चन् मासान् गोविनव विनतच्युचः कृष्णलीला कथां गायन् रमयामास गोकुलं यावन्त्यहानिनं तस्य वृते अवात्सित् स वोत्तवः व्रजौ वसां क्षणप्रायान् यासन् कृष्णस्य वार्तयः सरित्पणगिरि द्रोणीर्वीक्षण कुसुमिदान् द्रुमान् कृष्णं संस्मरार्यन् रेमहे हरिदासो व्रजौ वसाम दृष्ट्वैवम् आदिकोऽपिनः कृष्णावै सात्मविक्लवम् वोत्तव परमप्रेदस्ता नमस्य निरजगौ यदा परमधनप्रदौ भविः कोपवत्वो कोपन्त एव निखिलात्मनि रूढभावः वाञ्छन्ति यत् भवभियो मुनयो वयं च किं ब्रह्मजन्मभिर्
अनंत कदारसस्य प्रेम स्युः वनचरिर् व्यभिचार दुष्टाः कृष्णे चैष परमात्मनि रूढभावः नन्तिस्वरो अनुपतितो अभिदृशो अभिसाक्षात् श्रेयस्तनो जगतराज इवोपयुक्तः नायं श्रीः अङ्गः निदान्तरदे प्रसादः स्पर्योषितं नलिनगन्धरुचां कुदोन्यः तासोत्सवे अस्य भुजदण्डगृहीतकण्ठ तप्ताश्रितं य उदकात् रजवल्लवीनाम् आसामहो शरणरेण जुषामहं मत्स्यां वृन्दावने किमपि कुल्मल दौषधीनां यादश्च जमस्वजनमाद्यपदमश्च हित्वा बेजुर्मुखन्तपदभिः श्रुतिभिर्विमुख्यां यावे श्रियार्चितम् अजादिभिर् आप्तकामेर्योगेश्वरैरवि यथात्मनि रासगोष्ठ्यां कृष्णस्य तत्त्वबोधचरणारविन्दं न्यस्तं स्तनेषु विजहुः परिरप्यदापम् अन्ते नन्दव्रजस्त्रीणां पादरेणुम् अभिक्षसः अन्ते नन्दव्रजस्त्रीणां पादरेणुम् अभिक्षसः वन्दे नन्दव्रजस्त्रीणां पादरेणुम् अभिक्षसः व्यासं हरिकथोद्गीतम् पुनादि भुवनत्रयम् श्रीशुवाच आदिगोभिरनुज्ञाप्य यशोदां नन्दमेव च गोपन् आमन्त्र्य दासर्हो यास्यन्नारुरुहे तदम तं निर्गतं समासत्य नानोपायन पाणयः नन्दादयो अनुरागेण प्रवचन्नाश्रुलोचनाः मनसो वृत्तये स्युः कृष्णपादाम्बुजाश्रयः वाच अभिदायिनिर्नाम्नां कायस्तत्त्वप्रहणादिषु कर्मविप्राम्यमाननम यत्र ख्वाभिस्परेच्छया मङ्गलाचरितदानः सदिग्नः कृष्ण ईश्वरः एवं सभाजितो गोपः कृष्णभक्त्या रदादिभः उत्तव पुनरागच्छन् मधुराम कृष्णपालितम कृष्णाय प्रणिपत्याः भक्तित्रेकं रजौगसं वसुदेवाय रामाय राज्ञे चौपायणान् यदात् श्री हरि नमः शरण गोपिकाज गोविंद गोविंद चौपायणान् यदात् अद अष्टचत्वारिंशत्यः शिशुवच अदविज्ञाय भगवान् सर्वात्मा सर्वदर्शनः सैरन्त्र्य कामदत्तायः प्रियमिच्छन् गृहं ययो महार्कोपस्करैराट्यं कामोपायो ब्रह्मिदम मुक्तादम पदागाभिर्विदारण सयनासनैः सर्वैर्विर्देवैः षड्गन्धरविर्मण्डितम गृहं तमायान्तमवेक्ष्य सा आसनात् सत्यसमुत्थायैः जातसम्भ्रमा यदोपसङ्गस्य सयुभिरच्युतं सभाजयामास सदा सनादिभिः तदत्रसादयाभिभूजितः न्यषिदत्पूर्व्यम् अभिमृश्य चासनम कृष्ण अभिदुर्नमशयनं महाधनं विवेश लोहाचरिताञ्जनव्रतः स मज्जना लेपधूलभूषण स गन्धताम्बूल सुधासभादिभिः प्रसादित आत्मोपसचार माधवं सर्वेण विप्रमेक्षितः आहूय अन्तं नवसङ्गमक्रिय यशङ्कितं कङ्कणपोषिते करिः प्रकृत्यथल्याम् अधिवेश्य रामया रेम अणुलेपर्पणं पुण्यलेशयां सानङ्गतप्तकुचयोरुरसस्तथाक्षणो जक्रन्त्यनन्ताचरणेन रुचो नृजन्ति तप्तां स्तनान्तरकदम परिरप्यकान्तम् आनन्तमूर्तिम् अजहात् अदितिर्कतापं सैवं कैवल्यनादं तम प्राप्य दुष्प्रापम् ईश्वरम् अङ्गराकर्पणेनाहो दुर्भगेदमयाचद आह्वश्यतां विखप्रेष्ठः दिनानि हि कदिचिन्मया तमस्मनोत्सहे त्यक्तं सङ्गमनिधे अम्बुर्हेक्षण तस्य कामवरं तत्त्वः माणयित्वा च माणदः सहोत्तवेन सर्वेशः स्वधामागमदाच्युतं पुरारात्यं समारात्य विष्णुं सर्वेश्वरेश्वरम् पुरारात्यं समारात्यं विष्णुं सर्वेश्वरेश्वरम् यो वृणीते मनोग्राह्यम् असत्पात् कुमनीष्यसु अकुलभवनं कृष्णः सह रामोत्तपः प्रभुः किञ्चित् चिकीर्षेण प्रागात् अकुलप्रियकां यया सदा नरवरश्रेष्ठनारात् वीक्षः स्वपन्तवान् प्रत्युत्थाय प्रमुदितः परिष्वज्जाप्य आनन्दतः ननाम कृष्णं रामं च स धैराप्याभिवादितः पूजयामास विधिवत् कृतासन परिग्रहात् पादे वने जनेराभो तारयच्छरसान्तभः अर्घ्यनेनाम्बरे दिव्यर्खन्दशक्भूषणोत्तमैः आचत्वा सरसा आनन्द्यः पादावाङ्गगदौ मृजन् हर्षया वणुदाकुलः कृष्णरामो अभाषत तिष्ठ पापहदकंसः सानुभव भामितं कुलं भवत्यं पुत्रतां पृच्छात् तुरन्तश्च समेधितं
एवं प्रधान पुरुषः जगत्येदु जगन्मयो भवत्प्यन्न विनः किञ्चित् परमस्ति न चापरम् आत्मसृष्टमिदं विश्वम् अन्वाविश्य स्वशक्तिभिः ये दे बहुधा ब्रह्मण सुत प्रत्यक्ष गोचरम् यदा हि बोधेषु चराचरेषु मह्यादयो योनिषु पान्तिनाना एवं भवान् केवल आत्मयोनिषु आत्मः आत्मतन्त्रो बहुधा विपादि सुजस्यदोलं पसिपासि विश्वम् रजस्तमः सत्त्वगुणैः स्वशक्तिभिः न बध्यसे तत्गुणकर्मभिर्बह ज्ञानात्मनस्ते क्वच बन्धहेतुः देहात्युपाधिर् अनुविरुद्धत्वात् भवान् साक्षान्न विदा आत्मनः स्यात् अधुना बन्धस्तवनैव मोक्षस्तः स्यादं निगामस्त्वयि नो अविवेकः तयोदितो अयम जगतो हिताय यथा यदा वेदपदपुराणः वाच्येदपाखण्डपदे असद्यस्तदा भवान् सत्त्वगुणं विवर्ति सत्त्वं प्रभो अद्य वसुदेव गृहे अवतीर्णः स्वांसेन वारम् अवनेतुम् इहासि भूमेः अक्षयिनी सतवतेन सुरेतरांस राज्ञाम् अमुष्य च कुलस्य यशो वितन्वन् आद्यशुना वसतयः खलु भूरिभागः य सर्वदेव पितृभूत देवमूर्तिः यत्पादशौच सरलम त्रिजगत् गुणादिः सत्त्वं जगत् गुरुरादोक्षज या प्रविष्टः कः पंडितस्त्वपरं शरणं समीयात् भक्तिप्रियात् धृतगिरः सुहृदकृतज्ञात् सर्वान् तदादि सुहृदो भजतो अभिकामान् आत्मानम् अपचयो न यस्य दृष्ट जनार्दन भवानि खन्न प्रदीदो योगेश्वरी दुरापगतिः सुरेशः चिन्त्यासन सुदखलत्र धनाप्तहिगेः देहादिमोहरसनं भवदीयमायां शिशुगोच इत्यच्युत संस्तुतश्च भक्तेन भगवान् हरिः आकुलं संस्कृतं प्राह सभिर्भिः सम्मोहयन्निव श्रीभगवानुवाच त्वं नो गुरुः पितृभ्यश्च श्लाघ्यो बन्धुश्च नित्यदा वयन्तरक्षपोष्यश्च अनुगम्य प्रजाहिवः भवद्यता महाबाहनिषेभ्यः हर्कसत्तमः श्रेयस्कामेन्द्रविर्नित्यं देवा स्वात्तान सातपः न ह्यस्मयानि तीर्थानि न देवमृत्युलामयः न देवगणत्युलकालेन दर्शनादेव साधवः स भवान् सुहृदां वैनः श्रेयश्रेय चिकित्सयान् दीक्षा सात्वं पाण्डवानां गच्छस्त्वं त्वं ध्वजाह्वयम् विदर्य वरदे बालः सर्वमात्रः सुदिक्कितः आनीता स्वपुरं रक्ताज्ञा वसन्त इव विसुषम देशराजां भिखापुत्रो भ्रातृपुत्रेषति नदीः समो न वर्तते नूनं दुष्पुत्र वसुगो अन्तर्तुक्के गच्छ जानीहि तत्पुत्रम् अधुना सात्वसाधुवा रिक्ताय तत् विदास्यामः यदा सम सुहृतं भवेत् यच्चक्रूरं समादिश्य भगवान् हरिरीश्वरः सङ्गशृणुत्ववाक्यं वै तदा स्वपवनं ययो श्री हरे नमः शरणः गोविंद गोविंद आदियोगुणपञ्चसप्तमोऽध्यायः श्रीशुवाच स गत्वा हस्तन परमं गौरवेन्द्र यशोऽङ्कितम् अदर्श तत्रीय आम्बिकेयं स वैष्णवेतरं प्रदाम सहपत्रं च बाह्लिकं भारतपादं च गौतमं कर्णं सुयोधनं द्रोणिं पाण्डवान् सुहृता अपरान् यदा वत्तुपसङ्गम्यः बन्धुभिर्गान्तिनी सुतः सम्पृष्टस्थिः सुहृद्वात्तम स्वयं चापृच्छत् अव्ययम् उवासकदिशन्मासान् लक्ष्मीकृत्य विवत्सया दुष्प्रजस्य अल्पसारस्य गलच्छन्तानुवर्तिनः देजवोजः फलं बीजं प्रश्रयाब्दींश्च सद्गुणान् प्रजानराघं पात्यस्य न सगद्भिश्चिकीर्षितं कथञ्च तात्राश्चर्यत् वरदानात्यपेशलम् आचक्य सर्वमेव अस्महे प्रदा पितरयेव च प्रदा तद्भ्रातरं प्राप्तम् अक्रूरम् उपसर्त्य तम् उवाच जन्मनयम स्मरन्त्यश्रु कलेक्षणा अभिस्मरन्ति न संयः पितरव भ्रातरस्य मे महेन्द्र भ्रातृपुत्रस्य जामयः सखियेव च भ्रात्रेयो भगवान् कृष्ण शरण्य भक्तवत्सलः पितृशौचेयान् संस्मरति रामश्चाम्बुरहेक्षणः सावत्नमत्य शोचन्तीं मृगाणम हरिणीमिव सान्त्वयिष्यति मां वाक्ये पितृहीनांश्च बालकान् कृष्ण कृष्ण महायोगिने विश्वात्मने विश्वभावनः प्रपन्नं पाहि गोविन्द शिशुभिश्च आवसीदतीं नान्यत्तव पदाम्बोजात् पश्यामि शरणं दृढां विप्यतां नृत्य संसाराधीश्वरस्यापवर्गितां ते मम कृष्णाय शुद्धाय ब्रह्मणे परमात्मने योगेश्वराय भुवयोगाय त्वामहं शरणं गता शिशुवाच इत्यानुस्मृत्य स्वजनं कृष्णं च जगदीश्वरं प्रावृदत्तस्थिता राजन् भवतां प्रपितामही समदुःख सुख अक्रूरो विदुरश्च महाशः सान्त्वयामासु दुःखो सुरेन्द्रकुन्तीं
तत्पुत्रोत्पत्ति हेतुभिः यासन राजानम् अप्यत्य विषमं पुत्रलालसम अवदत्त सुहृतं मध्ये मन्त्रभिः सौहृदोदितं बहुरोवाच वैचित्रवीर्यत्वं गुरूणां कीर्तिवत्तलः प्रादुर्विपरदेः पाण्डु अधुना आसनमास्थितः धर्मेण पालयन्मुर्भिः प्रजाः शिलेन सञ्चयन् अर्थमान समस्पेशशय्ये कीर्तिम् अवाप्स्यसि अन्यथा त्वां शरणं लोके तर्हितो यास्यसे नमः यास्यसे तमः अस्मत्समत्वतस्व पाण्डवेषु आत्मजयेषु च यः चात्यन्तसंवासः कस्यचित् केनचित् सह राजन् सेनाभिः देहनः किमुः जायात्मजादिभिः एक प्रसूयते चन्तुर्येक एव पडीयते एक अनुपुङ्क्ते सकृतम् एक एव च दुष्कृतम् आधर्मोचितं स्मृतम् हरन्त्यन्य अल्पमेधसः सम्भोजनीयापदेशे जलानीव जलोकसः कृष्णादियानधर्मिणः स्वबुद्ध्या तमपण्डितम् जयकृतार्थं प्रहिन्वन्ते प्राणादाय सुधारयः स्वयं किल्बिषम् आदाय तैस्त्यक्तो नार्थकोविदः आसित्तार्थो त्यजत्यन्तं स्वधर्मविभुगस्तर्मः तस्माल्लोकमिमं राजन् स्वप्नमाया मनोरथम वीक्ष्याय आत्मना आत्मनं समशान्तो भव प्रभो धृतराष्ट्रवाच यदा वदति कल्याणिम वाचं दानपदे भवान् तदानयान् तत्कामि मत्य प्राप्य यदा मृतं तदापि सुन्दरता संव्यहृदिनः हस्ति यदि चले पुत्राणराघविषमे विद्युत् सौदामणि यदा यस्मदस्य विधिं को न विदुनोत्यन्यदा विदुनोत्यन्यदा पुमान् वमे भारावतारायः यो अवतीर्णो यतो कुले यो दुर्विमर्शपदय यजमायेन सृष्ट्वा गुणान् विभजते तदनु प्रविष्टः तस्मै नमो दुर्वबोधविहारतन्त्र संसारचक्रकथये परमेश्वराय शेषवाच इत्यभिप्रेत्यन्तपतिरभिप्रायं स यातवः स्वरूपिः समनुक्त्यादः पुनर्यद् पुरीमहात् सशंस रामकृष्णाप्यं धृतराष्ट्रविचेदुचितं पाण्डवान् प्रतिगौरः यदत्तं प्रेषितः स्वयम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां वैयासिक इति श्रीमद्भागवते महापुराणे वैयासिक अष्टादशसहस्रे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 49 अध्यायः समाप्तमिदं दशमस्कन्धस्य पूर्वार्धं श्रीकृष्णार्पणमस्तु। श्री हरे नमः शरणः गोपिका जीवनस्मरण गोविंद गोविंद जय जानकांत स्वामी जय जय राम राम सौर फलमणि की जय। उत्तरार्थम पूर्वार्थम मुझे राम राम सीतापति राम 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 श्री रामनाम संकीर्तन की जय। श्री स्वामी की जय। श्रीमद् भागवत भगवान की जय। ओम नमो भगवते वासुदेवाय। श्रीमद् भागवत महापुराणं दशम स्कंदम 10వ स्कंदम उत्तरार्थम अद पंचाशत्तम अध्यायः 50వ अध्यायं पारायणं मल्ल दशम स्कंदः उत्तरार्थः अद पंचाशत्तम अध्यायः श्रीशुकोवाच अस्ति प्राप्तिश्च कंसस्य महेश्वर भरतः अस्ति हि प्राप्तिश्च कंसस्य महेश्वर भरतर्षभ हृदयपत्तरि दुःखते येदस्म पितृगृहान् पितृम् अवधराजायः जरासन्ताय दुःखिते देहयान् चक्रतुः सर्वम् आत्मवैदव्य कारणम् सदत् अप्रियमाहन्यः शोकामर्षयुतो नृप अयादवे महिं कर्तुं चक्रे परममुद्यमम् अक्षयिनीभिर्विंशत्या दृश्यभिश्चापि सम्प्रतः यदुराजधानीं मधुरं न्यरुणत् सर्वतो दिशं निरीक्ष्य तत्फलं कृष्ण वत्पेलमेव सागरं स्वपरं ध्यान संवृत्तं स्वजनं च भयाकुलं चिन्तयामास भगवान् हरिः कारणमानुषः तद्देशकालानुगुणं स्वापदार प्रयोजनं हनिष्यामि बलं खेदत्तु विभारं समाहितं माकतेन समानितं वर्ष्याणं सर्वभूभुजम् अक्षयिनीभिः साख्यातं बडस्परदकुञ्जरिः मागतस्तन हन्तविह भूयः कर्ता बलोद्यमं यदत्तो अवतारो अयं गोपालहरणाय मे संरक्षणाय साधनं कृतो अन्येषां वदाय च अन्यो अपि धर्मरक्षायै देह सम्प्रियते
विरामयाप्यधर्मस्य काले प्रबोधः क्वचित् एवं ध्यायेत् गोविन्दः आकाशात् सूर्यवर्चसौ तदा उपस्थितः सत्यः ससोदव सपरिच्छदो आयुधानि च दिव्यानि पुराणानि यदर्चय दृष्ट्वा तानि ऋषिकेशः सङ्कर्षणमदाब्रवीत् पश्चाद्यवसनं प्राप्तं यदनं त्वापदाम प्रभो एषति रदा आयुधः आयुधानि च यानमास्ताय दक्षिणेदत्यसनात् स्वान् समुत्तर एतत्तु जन्मः साधनामीश सर्वकृत्य त्रयोविंशत्यनेकाख्यं भूमिर्भारम् अपागुरुः भूमिर्भार अपागुरु एवं समन्त्रे दासः तंसिदौ रजनो पुरात् निजक्मतः स्वायुधाट्यौ बलेनल्पीयसा आवृतौ सङ्गं तत्त्वं विनिर्गत्यः हरितारुगसारथिः अदाभूत् परसैन्यानां हृदि वित्रासभयभूतः तावाहमाहद वीक्ष हे कृष्ण पुरुषातम न त्वया योत्तमिच्छामि बालेनैकेन रजया उक्तेन त्वया मन्थनयोत्से या हि बन्धुहन् नवराम यदि सत्ता इत्यस्व धैर्यमुत्वः यत्त्वा वा मच्छरे छिन्नं देहं स्वज्यादिमाजहि मां जहि यत्त्वा वा मच्छरे छिन्नं देहं स्वज्याहि मां जहि शिवहणुवच नवेश्वरा विहत्तन्ते दर्शयन्त्येव पौरुषम न गृह्णीमो वचो राजन् आदरस्य मुमुषुदः शिशुवच जरासुदस्तावु आविशत्य माधव महाबलोकेन बलीयसावरणोत्तं ससैन्ययानध्वजं वाजसारथि सूर्यानलो वायुर्युवाप्रेणुभिः सुवर्णधाडध्वज चिक्ष्णितौ रदौ आलक्ष्यन्तौ हरिनामयोर्मृतये श्रियपुराट्टालकः हर्म्यगोपुरम समाश्रिता सममुहो सुचाचितः हरिः परानीकपयो मुखमुचं बहुः शिली मुखात् उल्पणवर्षपीडितम् स्वसैन्यमालोक्य सुरासुराच्छितम् यस्फूर्जयच्चार्ङ्ग सरासनोत्तमम् कृष्णनिषादङ्कद सन्ददच्छदात् ऋषमुञ्जित बाणभूखान् रक्तरदानकुञ्जरवाजपत्यन् निरन्तरं यत्तडादचक्रम् निर्गुणकुम्भः गलिनो निवेदन अनेकशो अस्पः सर्वरत्नकन्तरः हदा हदास्पत्वच सूदनायकः पदा यतश्चिन्न भुजोरुकन्तराः सच्चित्यमानत्विव देववाचनम् अङ्गप्रसूदः सतसो असुगापकाः भुजाहय पुरुषशीर्षकश्चप हदत्विपत्तिव हयग्रहकुलः हरुर्मेणः नरकेशशैला तनुस्तरङ्गायुध गुल्मसङ्कुलाः अच्युरिकावर्तभयानकः महामणिप्रवेगाभरणाश्म कषाग्रः प्रवर्तिता वीरभयावः मृतिः मनस्विनं हर्षकरिः परस्परं विनिग्धतारेण मुसलेन दुर्मदन संघर्षणेन अपरिमेय तेजसा बलं तदङ्कारनव दुर्गभैरव दुरन्तपार महदेन्द्रपालितं स्वयं प्रणीतं वसुदेवपुत्रयो विक्रीडितं तच्चकतीशयो परम सिद्धद्भवान्तं भुवनत्रयस्य समीहते अनन्तगुणः स्वलीलया नदस्य चित्रं फलपक्षनिग्रहस्तथापि मत्यानुवितस्य वर्ण्यते जक्राविरुद्धं रामः दशरथन्दमहाबलम् हदानीकावशिष्टासं सिंहं युवजसा दत्यमानं हतारादि पाशुवरुणमानुषैः वारयामास विगोविन्दस्तेन कार्यचिकित्सया स मुक्तलोहनादप्तं बीडितोपेरसम्मतः तपसि कृतसङ्कल्पो वारिदपदि राजभिः वाक्ये पवित्रार्थपदे नयनैः प्राकृतिरभिः स्वकर्मबन्धप्राप्तो अयं यदुभिस्ते पराभवः हदेषु सर्वानीकेषु नृपः बाह्यतरस्तदा अपेक्षितो भगवता महदान दुर्मना येहो मुखन्त अप्यक्षतद्वद्बलो निस्तीर्णारि बलार्णवः निहिर्यमाणस्कुसुमस्त्री दशैर् अनुमोदितः माधुरे उपसङ्गम्यः विज्वरैर्मुदितात्मभिः उपगीयमाणविजयः सूदमाहतपन्तिभिः सङ्गतुन्तुभयो नेतुं वेरिदूत्यान्यनेकशः वीणा वेण मृदङ्कानि पुरमविप्रविशति प्रभो शक्तमार्गं पृष्ठजनं पदाभिरलङ्कृतं निकृष्टं प्रमुखकोशेन कौतुकापत्तधोरणां निचयमानो नारिभिर्माल्यदत्यक्षत अङ्गुरैः परीक्षमाणसस्नेहं प्रीत्युत्फलितलोचनैः आयोधनगतं चित्तमनन्तं वीरभूषणं यदराजाय तत्सर्वमाहृतं प्रादिशत्प्रभुः एवं शब्ददशकृत्वस्तावत्यक्षहिनी बलः युधमागतो राजयदुभिः कृष्णपालितैः अक्षिन्वंस्तद्बलं सर्वं वृष्णैः कृष्णतेजसा
आदर्श स्पेश वनिकेशु त्यक्त आयात्तारिभिर्नृतभः अष्टादशमासं असंक्रामे आगामिनी तदन्तरः नारदप्रेषितः वीरः पवनः प्रत्यदृश्यते रुरदमतरामेत्यं दृश्यभिर्म्लेच्छ कोटिभिः त्रिलोके न प्रतित्वन्तो दृष्टिं श्रुत्वा आत्मसंविदां तं दृष्ट्वा चिन्तयत् कृष्णः सङ्घर्षणसमये सहायवान् अहो यदनां वचनं प्राप्तं शुभयतो महत् यमुना अयं निरन्ते अस्मानत्य दावन्महाबलः मावदाप्यत्यपस्व वा बलस्व वा आगमिष्यति आवयोत् इत्युदरस्य यत्यागन्तः जरासुदः बन्धर्वदिष्यत्यथवा यशस्वपुरं बलिः तस्मादत्य विदास्यामः दुर्गं श्रीपददुर्गमम् अत्र ज्ञानेन समादाय यवनं द्वादयामहे यदि समन्त्रे भगवान् दुर्गं पादश्रीगोचनम् अन्धसमत्वनगरं कृष्णात्पुतम् अचीकरत् दर्शते यत्र हेत्वाष्टम विज्ञानं शिल्पनैपुणम् तस्य सत्परवीदिभिः यदा वास्तु विनिर्मितम् सुरत्रमलदत्यान विचित्रोपवनान्वितम् हेमशृङ्गे दिवसभृग्भिः स्फाटिकाट्टालगोपुरैः राजदारकुटैः कोष्ठे हेमकुम्भरालङ्कृतैः रत्नकोटगृहैर्हेमै महामरकतस्थलैः वास्तुस्वलीनं च गृहैः फलभिश्च निर्मितम् साधुर्मध्ये चलाकिरणं यद्देव गृहोल्लसत् सुधर्मं पारिजातं च महेन्द्र प्राहिणोद्धरेः यत्र चावस्थितो मत्युः मत्यधर्मैः न युज्यते श्यामके कर्णाणवरुण हयान् शुक्लान् मनोजवान् अष्टो निधिपतिः कोशान् लोकपालौ यजोदयान् एतद्भगवतः तत्तमादिवृत्यमस्तचित्तये सर्वं प्रत्यर्पयामासुर्हरौ भूमिगते नृप तत्प्रयोः प्रभावेण निर्पः सर्वजनं हरिः प्रजापालने रामेण कृष्णः श्रवणमन्त्रितः यज्जगाम पुरत्वारात् पद्ममाणिनिरायतः श्रीहरे नमः शर्म शर्मः गोविंद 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 अदि एकपञ्चसप्तमोऽध्यायः श्रीशुवाच तं विलोक्य विनिष्क्रान्तं उज्जिहानं युवोडुभं दर्शनीयतमं श्यामं पीतकौशेयवस्त्रं श्रीवत्सवक्षतं प्राजकौस्तुभामुक्तकन्दरं कृततिर्कचतुर्बाहं नवकञ्चारुणेक्षणं नित्यप्रमुदितं श्रीमत् सुखबोलं शुचिस्मितं सुमुखारविन्दं विप्राणं स्फुरन् मकरकुण्डलं वासुदेव ह्ययमिति पुमान् श्रीवत्सलाञ्छनः चतुर्भुजा अरविन्दाक्षो वनमाल्य आदिसुन्दरः लक्षणे नारदप्रोक्तैर्नान्यो कविदमर्हति निरायुधस्य चलनपत्यं योत्से अनेन निरायुधः यदि निश्चित्यव्यवलः प्राप्तवन्तं परामुखम् अन्वदावत् जकुक्षुस्तं दुरापमपि वहिनां हस्तप्राप्तं विवात्पाणं हरिणा च पदे पदे हृदयतो दर्शयता दूरं यवनेश अधिकन्तरम पलायनं यदुकुलः जातस्य तव नोचितम् इति क्षिपन्नानुगतो नयनं बाबा हदा शुभः एवं शक्ताभिः भगवान् प्राविशत् गिरिगन्धरं स्वभिः प्रविश्य तत्र अन्यमं शयानं तत्सेननं नन्वसदूरमाणिक्य शेते मामिक साधुवत् इति मत्पाच्युतम् अन्धूढस्थं अदा समुदाडयत् इति स उत्तरचरं सुप्तशनैरुन्मील्य रोचने यशोविलोहयन् पार्श्वे तमत्राक्षेत् अवस्थितं स धावत् तस्य रुष्टस्य दृष्टिपादेन द्वारदः देखचेनाक्षिणा दग्धो भस्मसा तपवत् क्षणात् आदिवाच को नाम स पुमान् ब्रह्मण कस्य किं वीर्य एव च कस्मात् गुहं कथा शिष्ये किं तेजो यवनात्नः शशुवाच स इक्ष्वाकुकुले जातो मान्धातृतनयो महान् वचुकन्देदिख्यातः ब्रह्मण्य सत्यसङ्करः स याचितः सुरगणैर् आत्मचक्षणे असुरेभ्य परित्रस्तैस्तत्रक्षां स्व आह्रोच्चिरं लप्त्वा गुहं ते स्वपाणं मुचुकुन्दमताप्रपन्ने राजन् विरमतां कृच्छत् भवन्नः हरिपालनात् नरलोके परित्यज्य राज्यं निहतकण्टकम् अस्मान् पालयतो विरह कामस्तः सर्वोज्जितः सदा महेश्य भवतः न्यादिः अमात्यमन्त्रिणः प्रजास्तः तुल्यकालीयः आदना सन्ति कालिताः कालः बलीयान बलिनां भगवान् ईश्वराभ्ययः प्रजा कालयते क्रीडन पशुपालो यदा पशुन् वरं ऋणीश्व पत्यन्ते हृदय कैवल्यमत्यनः एक एव सरस्तस्य भगवान् विष्णुरभ्ययः एवमुक्तं सवेदानि देवान् अभिवन्त्य महाशः असयेष्टः गुहाविष्टो नित्रयः देवदत्तया स्वापं यादं यस्तमध्ये बोधयत्पाम् अचेतनः
सात्वया दृष्टमात्रस्तु भस्मी भवद् अक्षणात् यवनः भस्मसान्निधे भगवान् सात्वदर्शभः आत्मनं दर्शयामास मुचुकुन्ताय धीमहि तमालोक्य धनश्याम पीतको सहि वाससं श्रीवत्सवक्षसं राजकौस्तुभेन विराजितं चतुर्भुजं रोचमानं वैजयन्त्या च मालया चारुप्रसन्नवदनं स्फुरन् मकरकुण्डलं प्रेक्षणीयं त्रिलोकस्य सानुरागस्फीतेक्षणम् अभिच्य वयसं मृगेन्द्रोदार विक्रमं पर्यवृच्छन् महाबुद्धिस्तेजसा दास्य दर्शितः संगीतसलहैः दुर्दर्शमिव तेजसा मुचुकुन्दुवाच क्व भवानी सम्प्राप्त विपिने गिरिकपरे सत्यं पद्मपलाशाप्यां गचर उरुगण्डके किंचित् तेजस्विनां तेज भगवान् वा विभावसुः सूर्य सोम महेन्द्र वः लोकपालापरे अवरो अभिवाम् अन्यत्वं देवतद्देवानां त्रयाणपुरुषशपं यद्बाधसे गुहात्पान्तम् अतीव प्रभया यदा शुश्रूषताम् अव्यलीकम् अस्माकं नरपुङ्गवः स्वजन्म कर्म गोत्रभः कथ्यतां यदि रोचते वयं च पुरुषव्याघ्र ऐक्ष्वागाः श्रद्धवन्तभः वचुकुन्देति प्रोक्तो यवनास्मात्मज प्रभो शिरप्रचाकरश्रान्तो नेत्रयो वहादेन्द्रियः सय अस्मिन् विजने कामं केन वित्ताभिदो असना स्वाभिः भस्मीकृतः नूनं आत्मीयेनैव पापणः अनन्तरं भवान् श्रीमान् लक्षित अमित्रसाधनः तेजसा ते अभिषेक्येन बोधे द्रष्टुं न शक्नुमः अदोजसो महाभाग माननीय असि देहि नाम एवं संभाषितराज्ञा भगवान् बोधपावनः प्रत्यह प्रसन् बाण्या मेघनाद कबीरया श्री भगवानुवाच जन्म कर्मापि तानि हे सन्ति मे अंग सगसग न शक्यन्ते अनुसंख्यातम् अनन्तत्वान् मयाभिः वसित अजांसि विभुमेः पार्थिवान् उरुजन्मभिः गुणकर्मापि तानि न मे जन्मनि कथचित् कालत्रयो उपपन्नानि जन्मकर्माणि मे नृप अनुक्रमन्तनैवान्तं गच्छन्ति परमशिः अदाप्यत् अदनान्यङ्ग सुनिष्ठ कथित मम विज्ञाविदविदेन पुराहम धर्मगुप्तये पुनर्बालायमानानाम् असुराणां शयाय च अवतीर्णः यत्कुले गृहे वाणकदन्तभिः वदन्ति वासुदेवेति वसुदेवसुदम हिमता हि मां कालनेमिर्हतकंसः प्रलम्बात्याश्च सद्विषः अयं च यवनो रक्तः राजंसः दिग्मचक्षुषा स्वहमदवाणगृहात्तं गुहां वेदाम् उपागतः प्रार्थितवत्सलं पूर्वं त्वयाहम भक्तवत्सलः परान्वनेश्वराजेश्वर सर्वान् कामान् तदामिदे मां प्रपन्न जनकस्यन्न भूयो अर्हति शोचितम् शिशुवाच शीत्यक्तस्तं प्रणम्यहमुचुकुन्दमुदान्वितः ज्ञात्वा नारायणं देवं गर्गवाक्यमनुस्मरन् मुचुकुन्दवाच विमोहिताय जनैः समायः यदि ज्ञात्वां न वदत्यनर्थ दुःखे सुखाय दुःख प्रभवेश सज्जते गृहेष्योचित् पुरुषस्य वञ्चितः तत्त्वा जन दुर्लभमात्र मानुषं कथञ्चित् अभ्यङ्गम् अयत्नतो अनग वादनवन्तं न भजत्यासद्मतिर् गृहान्तगोपे फलितो यदा पशुः पादारविन्दं न भजत्यासन्मतिर् गृहान्तगोपे फलितो यदा पशुः अमेशकालो अजित निष्फलो गतो राजश्रियोन्नतं मदंस्य भूपतेः मत्यात्मबुद्धेः सुततारुके घोषपोषु आसच्यमानस्य दुरन्तचिन्तया कलेवरस्मिन् कडकुट्य सन्निभे निरूढमानो नरदेव इत्यहं ततो हृदे बाष्पफलान्यनेकवै त्वां परिणस्त्वा गणयन् सुदुर्मतः प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृत्तलोपं ऋषिकेशलालसम त्वमप्रमत्तः सकसापि पत्यसे सुल्यलिहाणो अहिरिवागुमन्तकः पुरा हृदयक्षेमं परिष्कृतैश्चरण मदङ्गजैर्वा हरदेव संस्थितः स एव कालेन दुरत्ययेन दे अलेवर विष्णुमि भस्मसंस्थितः निर्जित्य दिग्चक्रमबोधविग्रहो वरासनस्थः समराजविवन्तितः ऋषुषु मैदन्य सुखेषु विभूषितं दृढां पुरुष ईशविधीयते हरदि कर्माणि
तपस्सुनिष्ठितौ निवृत्तभोगस्तदपेक्षया ददत् पुनश्च भूयम् अहं स्वराडिति प्रवृत्तदर्शो न सुगाय कल्पते अपापवर्गो ब्रह्मदो यदा भवेश्चनस्य तर्कच्युत सत्समागमः सत्सङ्गमो यस्य तदैव सत्कदौ हरागरेशे तयि जायते मदिः मन्ये ममानुग्रह ईशदे कृतः राज्यानुबन्तापगमे यदृच्छया यः प्राप्यते साधुभिर्येकचर्यः वनं विविक्षति अखण्डमोपमिभिः न कामयान्यन्तपपादसेवनात् अकिञ्चन प्रात्यतमात् वरं विभो आरत्य वस्त्वं शबवर्गदं हरिः वृणीत हार्य परमात्मबन्धनं तस्मत् विसृज्याशिष ईश सर्वदः रजस्तम सत्त्वगुणानुबन्धनाः निरञ्जनं निर्गुणमात्मकं परम त्वां यन्ति मात्रं पुरुषम् अभजम्यहं चिरमिह वचनार्थस्तप्यमानो अनुतापे हविदर्शमित्रो अलक्त शांति कथंचित् शरणद समवेद त्वयि तत्पदाब्जं परात्मन् अभयमृतम् अशोकम पाहि मा आवन्नमीश शिवहनुवाच सार्वभौम महाराज पद्मधिस्थे विमलोचिता हरे प्रलोभितस्यापि न कामविगता यतः प्रलोभितः हरे यत्त्वम् अप्रमादाय वेत्ति तत् नदिर्मय्येकभक्तानाम् आशीर्भिर्विद्यते क्वचित् मुञ्चानानाम् अभक्तानां प्राणायाम आदिभिर्मनः अक्षणवासनं राजन दृश्यते पुनरुत्थितम् चरस्वमहिं कामं मय्यावेशितमात्मानः सह अस्तेव नित्यतावदुत्यं भक्तिर्मयि अनपायनिः शातधर्मस्थितो जन्तुनं न्यवधिर्रघयादिभिः समाहितस्तत्तपसः चक्ष्यगमन् मधुभाषितः जन्मज्ञानन्तरराजन सर्वभूत सुहृत्तमः वत्वा च परस्त्वं वै मामपेक्ष्यसि केवलं श्री हरि नमः शर्म शर्मः गोपिका जनस्मरण गोविंद गोविंद। आदत्ते पञ्चाशत्तमोऽध्यायः श्रीशुकोवाच इत्थं सानुगृहीत अहमेव कृष्णेन एक्ष्पाकुदन्तरः तं परिक्रम्य सन्नम्य चक्रम स गुहामुखात् स वीक्षः शुल्लकानुमत्यान् पशून् विरुत्तवनस्पतिन् मत्वा कलियुगं प्राप्तं जगाम दशमुत्तरं नवशतायुधो दीर्घोद्यत्सङ्गो गुणमुक्तसंशयः समादाय मन कृष्ण प्राविशत् गन्धमादरं तदर्याश्रमम् आसत्य नरनारायणालयं सर्वतन्त्र सह शान्तस्य तपसा आराधयत् हरिम भगवान् पुनरावृज्य पुरीं यमुनवेष्टिताम् हात्वां लच्च बलं निन्द्य तदिकमत्वार्हं तलं नीयमाने दले गोभिर्नृभिश्चाच्युत चोदितैः आजगाम जरा सन्तस्तयो विंशत्यनीकौ अनिकपः विलोक्य वेगरपसम विरुगसैन्यस्य मागतौ मनुष्यचेष्टामावन्नौ राजन् दुत्रुवधुर्तृतमं विहाय वित्तमप्रचुरम् अभिदः वीरभेदवत् अत्यमत्मबलाशाप्यं चेलदुर्बहुयो जनम् अलयमनोदुष्पः माहद प्रसन्न बलि अन्वदावत् रथानीहिर् एषयोर् अप्रमाणवित् प्रदृत्यवरम् अतिथ्यदूरं संशान्तौ दुङ्गमारुहदं गिरिं प्रवर्षणाख्यं भगवान् नित्यता यत्वर्षधिः गिरहो निलिनावाज्ञाय आदिखं च पदं जपः तदाह गिरिमेदोभिः समन्तात् अग्निमुत्सृजन् हदवत्पत्य तरसा दक्ष्यमाण नडादुभौ दशकयोजनोत्तुङ्गान् निवेदतुरधो भुवि अलक्ष्यमाणुरिपुनः स्वाणुकेन यदुत्तमः स्वपुरं पुनरायदौ समुद्रपरिगाम नृप स्वभिः तक्ताभिधि पुषा मन्वानो वलकेशवं वलमाकृष्य सुमहन्न महतान् माकुतो ययो अणत्ताधिपतिः श्रीमन्रैवधो रेवतिं सुतं ब्रह्मणा चोदित प्रादात् बलायेति पुरोदितं भगवानपि गोविन्दोऽपि येमि कुरुत्वः वैदर्भ्यभीष्मकसदाम श्रियो मात्रं स्वयंवरे प्रमत्य तरसाराज्ञः साल्वादिं चैत्यवक्षकान् वर्षतं सर्वलोकानां दाक्षपुत्रः सुतामिव राजोवाच भगवान् भीष्मकसदां रुक्मिणीं रुचिराननम राक्षसेन विधानेन उपयेम इति श्रुतं भगवान् श्रोतुमिच्छामि कृष्णस्यामि तेजसः यदा माकद साल्वादेन यद्यत्वा कन्यमुपाहरत् ब्रह्मन् कृष्ण कदा पुण्यां मातृलोकमलापहः अपाह लोकमलापहः मातृलोकमलापहः कोणतृप्यते शृण्वणः सुतज्ञ नित्यनूतनाः शिशुवाच राजा आसीत् भीष्मको नाम विदर्पाधिपतिर्महान् तस्य पञ्चापवनपुत्रः कन्यैका च वराननः रुक्म्यग्रजो रुक्मबाहुरनन्तरः रुक्मकेशो रुक्ममाली रुक्मिण्येषां स्वसा सदी
स्वसृत्य मुखन्तस्य रूपवीर्य गुणाश्रयः गतिर्गीयमाणास्तममेनः सदृशं पदिं तां वृत्तिलक्षणौदार्य रूपशीलगुणाश्रयं कृष्णश्च सदृशं भार्यं समुत्पादं मनोदते वन्दनामिच्छतां बदातुं कृष्णाय भगिनीन्द्रभः ततो निवार्य कृष्णात् रुक्मि चैत्यम् आमन्यत तदवेत्यासिता बाङ्की वैदर्भी दुर्मणा प्रशम व्यसन्त्याप्तं त्यजं कश्चित् कृष्णाय प्राहिणोत्तमं द्वारकंसं समप्येत्य प्रतिहारहे प्रवेशतः आपस्यदात्यं पुरुषमासीनं काञ्चनासने दृष्ट्वा ब्रह्मण्यदेवस्तम् अपरुह्य निजासनात् उपवेश्यार्थयान् चक्रे यदा आत्मानं दिवगसः तं भक्तवन्तं निःश्रान्तम् उपकम्य सतां गतिः पाणिना अभिवृशन् पादौ अव्यक्रस्तम् अपृच्छत् कश्चित् त्वजगरश्रेष्ठ धर्मस्य वृत्तसम्मतः वर्ततेनादिकृष्णेन सन्तुष्टमनसः सतः सन्तुष्टयश्किपत्येत ब्राह्मणो येन केनचित् हहीयमाणः स्वार्थधर्मात् स ह्यस्य अखिल कामदुःखे असन्तुष्ट असकृल्लोहान् आप्नोत्यपि सुरेश्वरः अकिञ्चनो अपि सन्तुष्टः सेदे सर्वाङ्गविज्वरः यप्रान् स्वलाभसन्तुष्टान् राधन सुबुधसुहृतमान् निरहङ्कारिणः शान्तान् दमस्यः सरसा असकृत्ते काचित्पः कुशलं ब्रह्मण रजराजितो यस्य हि प्रजाः सुखं वसन्ति विषयः पाल्यमानः स मे प्रियः यदस्तमाकतः दुर्गं निस्तीर्यः यदिच्छया सर्वं नः ब्रूहि अगुह्यम चेत् किं कार्यं करवामदे एवं संपृष्टसंप्रश्नः ब्राह्मण परमेष्ठिनां लीलागृहीतदेहेनः तस्मै सर्वम् अवर्णयत् रुक्मिणीवाच श्रुत्वा गुणान् भुवनसुन्दर शृण्वतां ते निर्विश्य कर्णविपरैर्हरतु अङ्गतापं रूपं दृशां दृशिमताम् अखिलात्तलाभं त्वय्यच्युताभिषदि चित्तम् अपत्रपं मे आत्ममहन्तमहति कुलशीलरूप विद्याभयो द्रविणतामभिरात्मतुल्यं धीरापतिं कुलपतिं न वृणीत कन्या काळेन्द्रसिंहनरलोक मनोभिरामं तन्मे भवान् कलुभृत परिरङ्गजायाम् आत्मर्पितश्च भवद अत्र विभो विदेहि महावीरपाकमभिवर्षतु चैत्यारात् गोमायुवन्मृग पदेर्बलिमम्बुजाक्षः पोत्यषदत्त नियम व्रतदेव विप्र पूर्वर्चनादिभिरलम भगवान् प्रदेशः आराधितो यदि कदाकृच अय्यत्य पाणिं कृष्णादिमेन तमकोशसुतादयो अन्ये स्वभाविनि त्वम् अजुतत्पहने वितर्पाण उत्सुप्त समेत्य प्रदनापतिभिः परितः निर्मद्य चैत्यमहदेन्द्र बलं प्रसख्य मां राक्षसेन विधिनोत्पह वीर्यशुल्काम् अन्धपुरान्तरचरीम् अनिहत्य बन्तुं त्वामुत्पहे खलमिति प्रपदां विपायं पूर्वेत्तिरस्ति महदि कुलदेवी यात्रा यस्यां बहिर्नववधूर्न् गिरिजाम् उपेयात् यस्याङ्ग्रपङ्कजरजस्नवनं महान्तो वाञ्छत् उमापतिरिव आत्मदयो दमो अपहत्ये यस्यां भुजाक्षर लभेदः भवत्प्रसादं जह्यामसन् प्रदकृशन् चदजन्मभिः स्यात् ब्राह्मणवाच इत्येतः गुह्यसन्देशः यदुदेव मया आहुर्दः विमर्श्य कर्तुं यश्चात्र क्रियतां तदनन्तरम् इति श्रीमद्भागवते महापुराणे दशमस्कन्धे उत्तरते रुक्मिणी उत्पाह प्रस्तावे 15-7 श्री हरे नमः शर्मः गोपिकार्जुन गोविंद गोविंद रुक्मिणी कल्याण नडकपोते पाकलाम रुक्मिणी अपकरण भगवान रेंडते पालमल्ल राम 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 अथ 53-7 श्रीशुवाच वैदर्भ्यसदु सन्देशमनिसंजः वृतरन्त्रः प्रहृत्य पालनापाणिं प्रहसन्निधमब्रवीत् श्रीभगवानुवाच तदाहमपि तच्चित्तः चित्रं च न लभे दिशि वेदः रुक्मिणः द्वेषन् ममोत्पाहो निवारितः तामानयिष्ये उन्मत्तः राजन्य अवसदान् मृदे मत्परम् अनवत्य अङ्गीं एदसो अग्निशिखामिव श्रीशुवाच उत्पहर्षं च विख्याः रुक्मिण्यः मधुसूदनः रथं संयोजतामासो दारुगत्याः सारथिं स चास्मै सैप्य सुग्रीवमेकपुष्पबलाहकैः
युक्तं रथमुपानीय रस्तस्थो प्राचीनकृतः आरुह्य सन्तलं सौरिजम् आरोप्य दुर्नगैः आनत्तादेहरात्रिणः विदर्पान् अगमत् हरिः राजस्य कुण्डिनपतिः पुत्रस्नेहवशं कतः सुबालय स्वां कन्यां दास्यन् कर्माण्यहारयत् परं सम्भ्रष्ट संसिक्त मार्गरत्या चतुष्पदम चित्रध्वजा पदागाभिस्तोरणिः समलङ्कृतम् शकन्दमाल्याभरणैः विरज अम्बरभूषितैः जष्टं सूर्यपुरुषैः श्रीमत् गगृहैः अकुरुदुभिदैः पितॄन् देवान् समुपचर्च विप्रांश्च विधिवन् नृप भोजयित्वा यदा न्यायं वाचयामास मङ्गलं स्वस्नादं सहितं कन्यां कृतकौतुकमङ्गलम् आहदां सुगमयुक्तेन भूषितं भूषणोत्तमैः चक्रुः सामरुक्ययजुर्मन्त्रैर्वत्वा चक्रुः सामरुक्ययजुर्मन्त्रैर्वत्वा रक्षां तुजत्तमः पुरोहितो अद्रवित् बहिः जुहाव गृहशान्तये हिरण्यरूप्य वा संसः तिलांशः गूढमिश्रितान् पादत्तदेवश्च विप्रेभ्यः राजा विधिविधामद्वरः एवं चेदिपदे राजा तमघोषसुताय वै हारयामास मन्त्रक्षैः सर्वमप्युदयोचितं मदचिद्भिर्गजानिगैः स्यन्दनैर्हेममालिभिः कत्यस्पसङ्कुलैः सैन्यैः परितः कुण्डिनं ययो तं वै विदर्पाधिपतिः समप्यत्याभिपूज्य च निवेशयामास मुदः कल्पितान् अनिवेशने तत्र साल्वा जरासन्तो तन्द्रवक्त्र विदुरदः आगुचैत्यपक्षीयः पौण्डकात्यः सगर्षसः कृष्णरामत्रिशो यत्तः कन्यां चैत्याय साधितम् यत्याकत्य हरेत् कृष्ण रामत्रियद्भिर्पतः यत्स्यामः संहतस्तेनः इति निश्चितमानसाः आजक्प्रभुपजः सर्व समग्रबलवाहनाः सत्त्वदत्त भगवान् रामः विपक्षीय नृपोद्यमम् कृष्णं चैकं कथं हत्तुं कन्यां खलः शङ्कितः बलेन महदा सात्तुं भ्रातृस्नेहपरिप्लुतः त्वरितकुण्ठितं प्रागात् अजास्परदपत्तिभिः भीष्मकन्या वरारोह काङ्क्षन् त्यागमनं हरेः प्रत्यापत्तिम् अवस्यन्ति त्यजस्याचिन्तयत्तदा अहोत्रियां मन्दरिद उत्पाहो मे अल्परादुषः न गच्छति अरविन्दाक्षो नाहं यत्यत्र कारणम् स्वभिः नावर्तते अत्याभिः मत्सन्देशो हरोत्वजः अभि मयि अनवत्यात्मः दुष्टः किञ्चित् जुगुप्सितं मत्पाणिग्रहणे न्यूनं नायादिः कृतोत्तमः दुर्भगाय न मे दाधः नानुकूल महेश्वरः देवीद्वा विमुखा गौः रुद्राणि गिरिगिरिचारुसति एवं चिन्तयति बालः गोविन्दः हृदमानसा यमिल यदा कालक्षः नेत्र चासु कलाकुले एवं मत्वा प्रदीक्षन्त्यः गोविन्दागमनं नृप रामपूरुर्भुजः नेत्रमास्फुरत् प्रियभाषिणः आदकृष्णविनिर्दिष्टः स एव त्यजसुत्तमः अन्धपरचरीं देवीं राजपुत्रीं तदर्शः सादं पृष्ठवदनम् अभ्यर्कात्मगतिं सदि आलक्ष्य लक्षणाभिज्ञा संवृत्यत शुचिस्मिता दस्य आवेद यत् प्राप्तं सशंस यदनन्तरं भक्तं च सत्यवचनम् आत्मोपनयनं प्रति तमा कथं समाख्याः वैदर्भ्यं सृष्टमानसा न पश्यन्ति ब्राह्मणाः प्रियमन्यन्ननाम स प्राप्तश्रुत्वा यदुदिहित प्राप्तश्रुत्वा स्वदुहितुं प्राप्तश्रुत्वा स्वदुहितुर् उत्पाह प्रेक्षणोत्सुको अप्रियाद्दूर्यकोशेन रामकृष्णो समर्पणैः मधुवर्कमुपाणिः वासं श्री वज्रजांसि सह उपायनान्यभीष्टानि विधिवत् समुपोचयत् तयोर्निवेशनं श्रीमत् उपकल्प्य महामतिः ससैन्यजुहोसानिकयोर् आदित्यं विदधे यदा एवं राज्ञां समेतानम यदा बीजं यदा वयः यदा बलं यदा वित्तं सर्वैः कामैः समर्पयन्त् कृष्णमाहदमागन्यः विदर्भपुरवासिनः आहत्य नेत्राञ्जलिभिः तन्मुखपङ्कजम् आसेव बाल्यापवितम रुक्मिण्यर्हति नापरा असो अप्यणवत्यात्मा वैष्म्य समुचितपदिः किञ्चित् सुचरितमस्तेन दृष्टस्त्रीलोककृत् अनुकृष्णादो वैदर्भ्यः पाणिमच्युतः एवं प्रेम खलाभक्तः वदन्ति स्म पुरोगसः कन्या चान्तपुरात् प्राकात् बड़ेर्गुप्ता अम्बिका
गुप्ताम्बिकालयं पत्यङ्गुणेजयः तृष्टं भवान्यः पादपल्लवं स च अनुध्यायति सम्यङ् मुखन्तचरणम्बुजं यदा मातृभिः साप्तं सखिभिः परिवारिता गुप्तराजबर्हेश्वरः सन्नतिरुद्यतायुधैः हृदयङ्गशङ्खपणवास्तूर्यवैर्यश्च जग्निर्ः नानोपहारबलिभिः वारमुख्यः सहसः सगन्धवस्त्रापरणे यजवल्पत्न्यः स्वलङ्कृतः गायन्तश्च स्तुवन्तश्च कायकः वाद्यपातकाः परिवार्य वदं जग्मुः सोदमाहतवन्तिनः आसत्यते विसतनं भवदपातक राम्बुजा अदोपस्पृश्य च शान्ताप्रविवेशाम्बिकान्तिकम् दाम्बहे प्रभयस बाणम विधिज्ञा विप्रयोषितः भवानीं पन्तयां चक्रुर् भवपत्नीं भवान् विधाम नमस्य त्वाम्बिके अभिक्ष्णम स्वसन्तानयुधमं शिवम मुह्यात् पतिर्मे भगवान् कृष्णस्तदनुमोदताम् अद्वैगन्ध अक्षतैर्दुर्वैर्वासः माल्यपोषणैः आणवहारबलिभिः प्रतिभावलिभिः पृथक् विप्रस्त्रिय पदिमधिस्तदा वै तथा पदिमधिस्तदा तैः समपूजयत् लवणपोपताम्बूल खण्डसूत्रबलक्षुभिः तस्य श्रियस्तः प्रदुः शेषं युयुजुराशिषः ताप्य देवीः तमश्चक्रे शेषं च चक्रुः वधूः मुनिव्रतमदः त्यक्तः निश्चक्रामाम्बिका गृहात् जगृह्य पाणिनावृत्यं रत्नमुत्रोपशोभिना तां देवमायामिव वीरमोहिनीं सुमध्यमङ्कुण्डलमण्डितारुणां श्यामं सिद्धं पार्पितरत्नमेखलाम् व्यञ्चस्तनिम कुन्दल संगीतक्षणां शुचिस्मितं बिम्बबलाधरत्युदिः सोनायमान त्यज कुन्दकुट्मलां पदा चलन्तीं कलहंसगामिनीं सिञ्चत् कलानूपुर दामशोभिना विलोक्यद्विरहमुः समागता यशस्विना तत्कृतहृच्छयात्युदाः यामिक्षते नृपदयस्तदु उदारहास क्रीडावलोकहृदचेतस उज्जितास्त्रः वेदश्रितः कजलतास्त्वकदा विमूढः यात्राचलेन हरि अर्पयतिम स्वस्वपाम शैवं चलयति सलपद्मकोशौ प्राप्तुं तथा भगवतः प्रसमीक्षमाणा उत्सर्य कामखरजिर् अलगानवाङ्गैः प्राप्तं ह्यैक्षत नृपाणि ततुषे अच्युतं सा तां राजकन्यां रथमारुरुक्षतिं यहर कृष्णत्वशतं समीक्षतां पदं समारोप्य सुवर्णलक्षणं राजन्यचक्रं परिपूय माधवः ततो ययो राम पुरोगमैः शनैः सुगालमत्यादिव बाघहृत्हरिः तम मानिना स्वापि भवन् रसक्षयं परे जरासन्दवशा न चेहरे अहोधिकस्मान् यच आत्तदल्बनां गोपिहृदं केसरिणां मृगैरिव श्री हरि नम शरण गोपिकार्जुन गोविंद गोविंद अद सदु पंचाशत्तमध्यायः रुक्मिणी कल्याण ಅಲೋ இந்த ಅಧ್ಯಾಯದೊಳಗೆ ಪೂರ್ತಿ ನಡೆಯುತ್ತೆ. ನಾಪತ್ತಿ ಸರಿ 54வது ಅಧ್ಯಾಯದೊಳಗೆ ಪೂರ್ತಿ ನಡೆಯುತ್ತೆ. ರಾಮ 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 ಅದ ಸದು ಪಂಚಾಶತ್ತಮಧ್ಯಾಯ ಶ್ರೀಶುಕವಾಚ ಇದು ಸರ್ವೇ ಸುಸಂವೃತ್ತಃ ವಾಹನಾರುಹ್ಯ ಪದಂಶತಃ ಸ್ವೈಷೈಃ ಬಲೆ ಪರಿಕ್ರಾಂತಃ ಅನ್ವಯ ತದಕರ್ಮಃ ದಾನಾಬದ್ಧತಃ ಕಾಲುಕ್ಯ ಯಾದವಾನೇಕಯೂತಪಾಃ ತಸ್ತಸ್ತತ್ ಸಮ್ಮುಖ तस्तत् सम्मुखराजन् विस्फुर्जः स्वतनुं शिते अश्वपृष्ठे गजस्कन्धे तदोपस्थिच्च कोपिताः मुमुचुः सर्वशानिः मेघा अत्रिष्वपो यदा पत्युर्बलं सरासारश्चन्नं वीक्ष्य सुमत्यमः सविडम् अक्षत्तत्तत्रवक्त्रमं भयविह्वललोचन रथस्य भगवानाहमास्म बहिर्वामलोचन विजंसत्यादनैवैतत् तावभे सात्रमं बोलम यशं तत्क्रमं विरह गतसङ्घर्षणादयः अमृष्यमाण नाराचर्य जक्नुर् हयगजान गदान वेदः शिरं से रजनाम् अस्मिनाम गजिनां भुवि सकुण्डलकिरीटनः सोष्णीशानी च कोडिशः हस्तसासि गदेश्वासः करव उरवाङ्ग्रयः अस्वास्पदर नागोष्ठ करमध्य शिरांसि च अन्यमान बलानेका विष्णुभिः जयकांक्षिभिः राजान विमुखा जगपुर जरासन्ध पुरत्सराः शशबाणं समप्यज्य सततारम इवादुरं नशत्वशं गदोत्साहं शिष्यत्पतनम् अब्रुवन्
स्वभो पुरुषसातुलः तौर्मणस्य मिदं त्यज न प्रिया प्रियो राजन नष्ट देहेषु दृश्यते यदा तारमये योषं तत्यधे कुहगच्छया एवं ईश्वर तंत्रो अयम ईहते सुखदुःखयोः सौरे सप्तदशाहं बहिः संयुतानि पराजितः त्रयोविंशतिभिः सैन्ये जिज्ञे एकमहं परम तदाप्यहं न शोचामि न प्रहृष्यामि कस्यचित् कालेन दैवयुक्तेन जानन विद्राविदं जगत् अधुनापि वयं सर्वे वीरयोधपाः पराजितः फल्कुतंत्र यदिभिः कृष्णपालितैः दिगो जिज्ञराधुना काल आत्मानुसारिणी तदा वयं विजयश्यामः यथा काल प्रदक्षिणः एवं प्रबोधितो वेत्रश्चैत्याघात् साणकपुरम् आदशेषापणस्ताभिः स्पंसं पुरं त्रिपाः रुक्मिणी राक्षसोद्बाहं कृष्णविट्टासहन् ससुः पृष्ठदान्वगमत् कृष्णम् अक्षहिन्या हृदयबलिः रुक्म्यमर्षि सुसंदत्तः शृण्वतां सर्वभूभुजां प्रतिचक्रे महाबाहुर्दर्शित दंसितः सरासनः आहत्वा समरे कृष्णम् अप्रत्युह्य च रुक्मिणी में उन्दिनं न प्रवेक्ष्यामि सत्यमेतत् रविमिवः इत्यत्ररथमारुह्य सार्धं प्राह सत्वरः चोदयास्मान् यदा कृष्णस्तस्य मे संयुगं भवेत् अत्यहं श्रीधर्वाणिर्वाबालस्य सुधर्मदेः नैशः बीजमदं देहः स्पशामि रसवं हृदा जगत्तमानकुमतिर् ईश्वरस्य अप्रमाणवित् अदेनैकेन गोविन्दं दृष्टदृष्टेत्यदाह्वयत् तदर्विकृष्य सत्सुदृढं जग्ने कृष्णं त्रिभिः सदैः आहचात्र क्षणं दृष्ट यदुनां कुलपांसन कुत्र यासि स्वसारम्यः मुषित्मः त्वांशवत्तः अभिः हरिशत्यमदं मन्त्र मायनः कुलयोधिनः यावन्नमे अदो बाणः सयेदा मुञ्चदारिकां स्वयं कृष्णो तनुश्चत्वः षड्भिर्व्याध रुक्मिणम् अष्टभिच्छद्रुहवाहनद्वाप्यां सोदं त्वजं त्रिभिः सचान्यत् रणराधाय कृष्णं विव्याध पंचभिः तैस्तार्धः सरौकैस्तु चेत्तनरक्षितः पुनरन्यत्तु वा तत् अदप्यच्चनत् परिकं पर्चिषं सोलमं चर्मासि शक्तिदोमरौ यद्यदायुधम् आदत्तः तत्सर्वं स असिनत् हरिः अदो रथत् तव प्रत्यगर्कपाणिर्जिगांसया कृष्णमप्यत्रवत् कृतः पतङ्गैव पावकं तस्य चावदतः कर्कं तरसश्चर्म देशभिः चेषुभिः चित्वा सिमाददे नितिक्मं रुक्मिणं हन्तुमुद्यतः कृष्णप्रात्रवदोत्योऽहं रुक्मिणी भयभक्फलः पतित्वः पादयोर्वर्तुर्वाच करणं सदि योगेश्वरा प्रमेय आत्मन्य देव जगत्पथे हन्तुं नार्कसि कल्याणब्रादरं मे महाभुज शिशुगोच तया फलित्रा सविकद्विदाङ्गया सुचा वसुष्यन् मुखरुत्तखण्ड्या आदर्य विशंसित हेममालः गृहीतपादकरुणो न्यवर्तते शैलनः बत्वा तमसाधुकारणं सस्मर्शुकेशं प्रवपन्नं व्यरूपयत् तावन्ममर्तः परसैन्यमद्भुतं यदुप्रवीरजननीं यदा गजाः कृष्णान्तिकमुपप्रजः तत्र रुक्मिणं तदा बोधं हतप्रायं दृष्टः संघर्षण विमुख विमोच्य पत्तं कर्णः भगवान् कृष्णम् अब्रवीत् असात्पितं तया कृष्ण कथमस्मत् जुगुप्सितम् अपनं स्मश्रुकेशानं वैरूप्यं सुहृदवतः मयि अस्मान् साप्तसूयेत प्रादुर्वैरूप्य विचिन्तया सुखदुःखदो न चान्यो अस्ति यदा स्वकृतमुख्योपमान् बन्धुर्वदार्हदोषापि बन्धुर्वदमहदे त्याज स्वनैव दोषणः हत किं हन्यते पुनः क्षत्रियाणामयं धर्म प्रजापति विनिर्मितः प्रातापि प्रातरं हन्यत् येन वरतरस्ततः राज्यस्य विमर्वितस्य स्त्रियः मानस्य तेजसः माननान्यस्य वा हेतुः श्रीमदान्तः क्षिपन्तिः तवेयं विषमा बुद्धिः सर्वभूतेषु दुष्कृतां यन्मन्यसे सदा भद्रं सुहृतं भद्रमज्ञवत् आत्ममोहो नृणां एष कल्प्यते देवमयः सुहृत् दुष्कृत् उदासीन इति देहात्ममानिनाम् एक एव परोक्षात्मः सर्वेषामपि देहिनां हानेव गृह्यते मूढे यदा ज्योतिर्यदा नभः देह आत्यन्तमान्येष द्रव्यप्राणगुणात्मकः आत्मन्यविद्यया क्लुप्तः संसार यदि
संसार यदि देहिनम आत्मनहन्येन संयोग वियोगश्च सदि तदित्यदुत्पात् तत्र प्रसिद्धे तत् रोपाप्यम यदा रवेः जन्मादयस्तु देहस्य विक्रियः आत्मनः क्वचित् फलनामेव नैवेन्दोर्वृदिर्ह्यस्य गुहोरिव यदा शयन आत्मनं विषयानं फलमेव च अनुभक्ते अप्यसत्यर्थे तदा आप्नोत्यबुधोपमम् तस्मादज्ञानजम सोगम आत्मशोष विमोहनम् तत्त्वज्ञानेन निष्कृत्य स्वस्था भव शुचिस्मिते शिशुवाच एवं भगवता तन्भिः रामेण प्रतिबोधिता अयमनस्यं परित्यज्य मनोबुद्ध्या समादधे प्राणावशेषवत्सृष्टः त्रिद्भिर् स्मरण विरूपकरणम् यदात्ममनोरथः चक्रेपोच खडं नाम निवासाय महत्पुरम् आहत्वा दुर्मदिं कृष्णम् अप्रत्युह्य यवीयसमे कुण्ठिनं न प्रवेक्ष्यामि इत्युक्त्वा कुण्ठिनं न प्रवेक्ष्यामि इत्युक्त्वा तत्रावसत्तरुषा भगवान् भीष्मको सदां एवं नित्यत्य भूमिपान् परमाणीय विधिवत्तु उभयेमे गुरुत्वः तदा महोत्सवो नृणम यदुपद्यं गृहे गृहे अभूतानन्य भावानां कृष्ण यदुपदौ नरानादृश सुमुदितः प्रमृष्टमणिकुण्डलाः वारिबर्हम् अवाजह्रुर्वारयोश्चित्रवाससोऽहं सा वृष्टिपुर्युत्तविदेन्द्रकेतुभिः विचित्रमाल्य अम्बररत्नधोरणिः अभो प्रदीप्ताज्युगलक्लुप्त मंगलेर आवर्ण कुम्भागुरुधूपदीपकैः सिक्तमार्ग मदच्छिद्भिर् आहूतप्रेष्ठ भूभुजां गजेत्वात्सु परामृष्ट अम्बाभूगोपशोभिता कुरुसञ्जय कैकेय्य विदर्प यदुकुन्तयः विदो मुमुदिरे तस्मिन् सम्भ्रमात् परितापतां रुक्मिण्याहरणं सत्त्वा गीयमाणं सतसतः राजन् राजकन्यस्य बभुवुर् वृषविस्मिताः द्वारकायाम् अभूत् राजन् महामोद पुरोगसाम् द्वारकायाम् अभूत् राजन् महामोदः पुरोगसाम् रुक्मिण्या रमयो भेदं दृष्ट्वा कृष्णं श्रियपदिम रुक्मिण्या रमयो भेदं दृष्ट्वा कृष्णं श्रियपदिम रुक्मिण्या रमयो भेदं दृष्ट्वा कृष्णं श्रियपदिम इति श्रीमद्भागवते महापुराणे संहितां दशमस्कन्धे उत्तरार्थे रुक्मिण्युत्वाहे चतुपञ्चाशत्तमोऽध्यायः अधपञ्चाशत्तमोऽध्यायः श्रीशुकुवाच आमस्तु वासुदेवं स रक्तः प्राक् पुत्रमन्येन देहोपपत्तिये भूयस्तमेव प्रत्यपत्यत श्रीहरे नमः शरणमः गोपिका जीवनस्मरण गोविन्द गोविन्द राधे कृष्ण रुक्मिणी कृष्ण नमो नमः लक्ष्मी मनाला लक्ष्मी नारायण नमो नमः सीताराम नमो नमः அது மேலே ருக்மிணி கல்யாணத்தோடு பூர்த்தி பண்ணிக்கலாம். ராம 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 ராம. ருக்மிணி கல்யாணமே வைபோகமே ராதா கல்யாணமே சீதா கல்யாண வைபோகமே ராம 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 சீதாபதே ராம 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 राम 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 गोपिका गोविंद गोविंद राम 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 जय जाने जय राम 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 राम
राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम राम। श्री राधा कृष्ण भगवान की जय। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। श्री राम की जय, राधा कृष्ण भगवान की जय, सर्व सलमन की जय। स्वस्ति प्रजाप्य परिवार न्यायेन मार्गेण महिमैषः ओ ब्राह्मणेभ्यः सोमस्य नित्यं लोकाः समस्ताः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियः वा बुद्ध्यात्मनोपकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीरामस्तु राम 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 நமோ நமः. அதை பூர்த்தி பண்ணிப்போம். ருக்மிணிகள் அந்த பூர்த்தி பண்ணிக்கிறோம். இது 4வது நாள் 5வது நாள் பாராயணம். அது அடுத்தது அம்சாக்கியானம், அப்புறம் பூர்த்தி. ராம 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 राम राम राम। श्री रामनाथ की जय, श्रीमद भागवत भगवान की जय, सावरा साधु मंडली की जय, आंजनेय स्वामी की जय, श्रीमद भागवत भगवान की जय। राम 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 राम।